चंदन बीसी शिवगुप्ता गुरुप्रसाद काशपुत्र एनजी विष्णुप्रसाद कौशिकगुप्ता सुदर्शनराव भारद्वाज गुप्ता रघुनाथ शर्मा श्रीवत्स गुप्ता रविकुमार वशिष्ठ गुप्ता टीआर जयसिंह वशिष्ठ गुप्ता माला वशिष्ठ गुप्ता के श्रीनाथ गौतम गुप्ता विक्रम गोपाल दीक्षित कौशिकगुप्ता वामन सुधींद्र भारद्वाज गुप्ता नारायणाय परिपूर्णेशोषि प्रमा वाहि प्रमा बद्यस्वा वस्वरिदिवा तासामुहस्मैतां चतुर्थी आप्नुवन्ति अन्नं ब्रह्म अन्नगुह्यभूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते अन्नाद्भूतानि जायन्ते अद्यतेति च भूतानि तस्माद्वा एतस्मादन्नरसमयान्योन्द आत्मा प्राणमये ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः सुपरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्धा पितृदेवो भवान् तिथिदेवो भवान् तानि सेवितव्यानि तस्मान्मनोमयाज्ञोन्तर आत्मविज्ञानम् तेनैष पूर्णः तस्य पुरुषविधता तस्य श्रद्धैव शिरः ऋतं दक्षिणं सत्यमुत्तरपक्षः योग महत्पुच्छं प्रतिष्ठा आशिष्टो दृढिष्टो बलिष्ठः सर्वावित्तस्य पूर्णः श्रोत्रियस्य च कामः तस्य ये ये गतं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानां देवानामानन्दः क्षत्रेषु सर्वमित्याकाशे प्रतिष्ठावान् भवति महान् भवति मानवान् भवति वन्दे एस्मै गामा भवान् भवति प्रियेण म्रियन्ते द्विजन्तस्स पत्नाः कश्चन चक्षुषा पश्यति कश्चनैनम् सम्भूतो हिरण्यगर्भ इत्यष्टौ
वाजिनं सोमगुं राजानं वरुणमग्निमन्वारवामहे।